बुद्धि विनाशाय दीपज्योति नमोस्तुते दीपज्योति नमोस्तुते दीपज्योति परब्रह्म दीपज्योति जनार्दन दीपज्योति परब्रह्म दीपज्योति जनार्दन दीपो शुभं कुरु त्वं कल्याणम् आरोग्यं धनसम्पदः शुभं कुरु त्वं कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय दीपज्योति नमोस्तुते दीपज्योति नमोस्तुते दीपज्योति परब्रह्म दीपज्योति जनार्दन दीपज्योति परब्रह्म दीपज्योति जनार्दन दीपो हरतु मे पापं सन्ध्यादीपनमोस्तुते शुभं कुरु त्वं कल्याणम् आरोग्यं धनसम्पदः शुभं कुरु त्वं कल्याणम् आरोग्यं धनसम्पदः शुभं कुरु त्वं कल्याणम् आरोग्यं धनसम्पदः आरोग्यं धनसम्पदः शुभं कुरु त्वं कल्याणम् आरोग्यं धनसम्पदः ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः पुरोतदस्य यद्वैश्यः तद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीत् अन्तरिक्षं तीक्ष्णोज्जौ समवर्तदा దీపం జ్యోతి మన బ్రహ్మం దీపితం దీపం అంపికే ఆయనకి ఇష్టమైంది పువ్వులు ఒకంత పిల్లలు వచ్చి పిల్లలు ఈ పువ్వుల్ని నెహ్రూ గారి దగ్గర పెట్టండి పెట్టండి అందరికీ నమస్కారం ముస్లింగా దీని తెలుగు నేను అరబీ మాట్లాడుతాను Alhamdulillahi Rabbil Alamin